तपस्वाध्यायनिरतं तपस्वी वाग्विदां वरं नारदं परिपप्रच्छ वाल्मीकिः मुनिपुङ्गवं कोन्वस्मिन् साम्प्रतं लोके गुणवान् कश्चवीर्यवान् धर्मज्ञश्च कृतज्ञश्च सत्यवाक्यः दृढव्रतः चारित्रेण च को युक्तः सर्वभूतेषु कोहितः विद्वान् कः कस्समर्थश्च कश्च एकप्रियदर्शनः आप्तवान् कः को जितक्रोधः आत्मवान् कः जितक्रोधः आत्मवान् कः जितक्रोधः द्युतिमान् को अनसूयकः कस्य बिभ्यति देवाश्च जातरोषस्य संयुगे एतदिच्छामि अहं श्रोतुम् परं कौतूहलं हि मे महर्षे त्वं समर्थोऽसि ज्ञातुम् एवं विधं नरम् श्रुत्वा चैतत् लोकज्ञः त्रिलोकज्ञः वाल्मीकेः नारदो वचः श्रूयतामिति च आमन्त्र्य திருப்பி சொல்ல முடியுமா? சேர்த்து சொன்னா சாமந்திரிய च आमन्त्र्य प्रहृष्टः वाक्यमब्रवीत्
वाक्यमब्रवीत् बहवः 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 दुर्लभाश्चैव दुर्लभाश्चैव ये त्वया कीर्तिता गुणाः मुने वक्ष्यामि अहं बुद्ध्वा तैर्युक्तः श्रूयतां नरः इक्ष्वाकुवंशप्रभवः इक्ष्वाकुवंशप्रभवः रामो नाम जनैश्रुतः नियतात्मा महावीर्यः धृतिमान् वशी बुद्धिमान् नीतिमान् वाग्मी श्रीमान् शत्रुनिबर्हणः शत्रुनिबर्हणः विपुलां सः महाबाहुः कम्बुग्रीवः महाहनुः महोरस्कः महेश्वासः गूढजद्रुः अरिन्दमः आजानुबाहुः सुशिराः सुललाटः सुविक्रमः समः दासन स्वामी समः समविभक्ताङ्गः स्निग्धवर्णः प्रतापवान् पीनवक्षा विशालाक्षः लक्ष्मीवान् शुभलक्षणः धर्मज्ञः सत्यसन्धश्च प्रजानां च हितेरतः यशस्वी ज्ञानसम्पन्नः शुचिः वश्यः
समाधिमान् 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 प्रजापतिसमः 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 श्रीमान् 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 धाता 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 रिपुनिषूदनः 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 रक्षिता जीवलोकस्य रक्षिता जीवलोकस्य रक्षिता जीवलोकस्य धर्मस्य परिरक्षिता धर्मस्य परिरक्षिता धर्मस्य परिरक्षिता रक्षिता स्वस्य धर्मस्य रक्षिता स्वस्य धर्मस्य रक्षिता स्वस्य धर्मस्य स्वजनस्य च रक्षिता स्वजनस्य च रक्षिता स्वजनस्य च रक्षिता वेदवेदाङ्गतत्त्वज्ञः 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 धनुर्वेदे च निष्ठितः धनुर्वेदे च निष्ठितः धनुर्वेदे च निष्ठितः सर्वशास्त्रार्थतत्त्वज्ञः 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 स्मृतिमान् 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 प्रतिभानवान् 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 सर्वलोकप्रियः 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 साधुः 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 अधीनात्मा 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 विचक्षणः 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 सर्वदाभिगतः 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 सद्भिः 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 समुद्रैव सिन्धुभिः समुद्रैव सिन्धुभिः समुद्रैव सिन्धुभिः आर्यः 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 सर्वसमश्चैव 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 तदैव प्रियदर्शनः तदैकप्रियदर्शनः तदैकप्रियदर्शनः सदैव सदैकैव सदैव प्रियदर्शनः तदैव प्रियदर्शनः तदैव प्रियदर्शनः स च सर्वगुणोपेतः तत् सर्वगुणोपेतः तत् सर्वगुणोपेतः कौसल्यानन्दवर्धनः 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 समुद्रैव गाम्भीर्ये समुद्रैव गाम्भीर्ये समुद्रैव गाम्भीर्ये धैर्येण हिमवानिव धैर्येण हिमवानिव धैर्येण हिमवानिव विष्णुना सदृशः विष्णुना सदृशः विष्णुना सदृशः वीर्ये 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 सोमवत् प्रियदर्शनः सोमवत् प्रियदर्शनः सोमवत् प्रियदर्शनः कालाग्निसदृशः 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 क्रोधे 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 क्षमया पृथिवी समः क्षमया पृथिवी समः क्षमया पृथिवी समः धनदेन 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 समस्यागे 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 सत्ये धर्म इवापरः सत्ये धर्म इवापरः सत्ये धर्म इवापरः तमेवं तं एवं गुणसम्पन्नम् एवं गुणसम्पन्नं रामं रामं सत्यपराक्रमं सत्यपराक्रमं श्रेष्ठं ரெண்டு பாடம் இருக்கு. ஜேஷ்ட குணயுக்தம் ஒரு பாடம் இருக்கு, சேஷ்ட குணயுக்தம் ஒரு பாடம் இருக்கு. ஜேஷ்ட குணயுக்தம் ज्येष्ठगुणैर्युक्तं பிரியம் प्रियं दशरथसुतं दशरथसुतं प्रकृतीनां हितैर्युक्तं प्रकृतिप्रियकाम्यया यौवराज्येन यौवराज्येन संयोक्तुं
संयोक्तुम् ऐच्छत् ऐच्छत् प्रीत्या महीपतिः प्रीत्या महीपतिः अडिये போருமா ஏன்னா 20 ஸ்லோகம் அந்த அரை ஸ்லோகம் வாக்கிய பூர்த்தியாட்டோன்னு அது வரை நிறுத்தினேன் 20 ஸ்லோகம் तपस्वाध्याय निरतम् तपस्वी वाग्विदाम्बरम् नारदं परिपप्रच्छ वाल्मीकिर्मुनिपुङ्गवम् कोऽन्वस्मिन् साम्प्रतं लोके गुणवान् कच्च वीर्यवान् धर्मज्ञश्च कृतज्ञश्च सत्यवाक्यो दृढव्रतः चारित्रेण च को युक्तः सर्वभूतेषु कोहितः विद्वान् कः समर्थश्च कश्चैकप्रियदर्शनः आत्मवान् कः क्रोधः बुद्धिमान् कोनसूयकः कस्य बिभ्यति देवाश्च जातरोषस्य संयुगे वेददिच्छाम्यहं श्रोतुम् परं कौतूहलं हि मे महर्षे त्वं समर्थोऽसि ज्ञातुमेवं विधं नरम् श्रुत्वा चैतते त्रिलोकज्ञः श्रुत्वा च एतत् त्रिलोकज्ञः श्रुत्वा चैतत् त्रिलोकज्ञः वाल्मीकिर्नारदो वचः श्रूयतामिति चामन्त्र्य हृष्टो वाक्यमब्रवीत् बहवो दुर्लभाश्चैव ये त्वया कीर्तिता गुणाः गुणे वक्ष्याम्यहं बुद्ध्वा तैर्युक्तः श्रूयतां नरः इक्ष्वाकुवंशप्रभवः रामो नाम जनैः श्रुतः
रामो नाम जनैस्तुतः रामो नाम जनैस्तुतः नियतात्मा महावीर्यः नियतात्मा महावीर्यः नियतात्मा महावीर्यः धृतिमान् धृतिमान् वशी धृतिमान् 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 वशी धृतिमान् धृतिमान् वशी बुद्धिमान् नीतिमान् वाग्मी बुद्धिमान् नीतिमान् वाग्मी बुद्धिमान् नीतिमान् वाग्मी धीमान् शत्रुनिवर्धनः श्रीमान् शत्रुनिबर्हणः श्रीमान् शत्रुनिबर्हणः विपुलांसो महाबाहुः विपुलांसो महाबाहुः विपुलांसो महाबाहुः कम्बुग्रीवो महाहनुः ग्रीवो महाहनुः महोरस्थो महेश्वासो महेश्वासः महोरथो महेश्वासः महोरथो महेश्वासः गूढजत्रुररिन्दमः गूढजत्रूररिन्दिमः गूढजत्रूररिन्दिमः गूढजत्रुः अरिन्दमः गूढजत्रुररिन्दमः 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 गूढजत्रुனா இந்த ஒரு சிலருக்கு இந்த தோள்பட்ட எலும்பெல்லாம் தெரியும். அந்த எலும்பெல்லாம் தெரியாத ராமன், அதாவது இது இருக்குன்னு அர்த்தம், மாம்சம் இருக்குன்னு அர்த்தம். அதாவது ஒரு சில புருஷாளுக்கு இந்த கழுத்துலேருந்து தோள்பட்டைக்கு போறக்கூடிய எலும்பு இருக்குல்ல, அந்த எலும்பெல்லாம் தெரிஞ்சா உத்தம புருஷ லட்சணம் இல்லை. இந்த எலும்பு அதெல்லாம் மறைக்கப்பட்டு இருக்கு சதையாலேன்னு அர்த்தம் இருக்கு. ஆஜானுபாஹு சுஷிராஹ सुललाट सुविक्रमः समः समविभक्ताङ्गः समः समविभक्ताङ्गः समवा समविभक्ताङ्गः समवा समविभक्ताङ्गः स्निग्धवर्णप्रतापवान् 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 नीलवक्षा विशालाक्षः नीलवक्षानिशालाक्षः नीलवक्षानिशालाक्षः लक्ष्मीवान् शुभलक्षणः लक्ष्मीवान् शुभलक्षणः लक्ष्मीवान् शुभलक्षणः. அப்புறம் நீங்க மனப்பாடம் பண்ணி சேர்த்து சொல்லும் போது விஷாலாட்சகான்னு பிரிச்சு சொல்லும் போது சொல்லணும். உதாரணத்துக்கு பீனவக்ஷா விஷாலாட்சா பிரிச்சு சொல்லும் போது, ஒரே வாக்கியமா சொல்லும் போது பீனவக்ஷா விஷாலாட்சோ லக்ஷ்மிவான் சுபலக்ஷணः தர்மஜ்ஞः சத்யசந்தச்ச தர்ம சொல்லிட்டு மாடி சொல்லு धर्मज्ञः सत्यसन्धश्च धर्मज्ञः सत्यसन्धश्च प्रजानां च हिते रतः प्रजानां च हिते रतः प्रजानां च हिते रतः यशस्वी ज्ञानसम्पन्नः यशस्वी ज्ञानसम्पन्नः यशस्वी ज्ञानसम्पन्नः शुचिर्वश्यः समाधिमान् शुचिर्वश्यः समाधिमान् शुचिर्वश्यः समाधिमान् प्रजापतिसमश्रीमान् प्रजापतिसमश्रीमान् धाता रिपुनिषूदनः पुरिशूदनः धाता रिपुरिशूदनः रक्षिता जीवलोकस्य रक्षिता जीवलोकस्य रक्षिता जीवलोकस्य धर्मस्य परिरक्षिता धर्मस्य परिरक्षिता धर्मस्य परिरक्षिता रक्षिता स्वस्य धर्मस्य रक्षिता स्वस्य धर्मस्य रक्षिता स्वस्य धर्मस्य स्वजनस्य च रक्षिता स्वजनस्य च रक्षिता स्वजनस्य च रक्षिता वेदाङ्गतत्त्वज्ञः वेदवेदाङ्गतत्त्वज्ञः वेदवेदाङ्गतत्त्वज्ञः धनुर्वेदे च निष्ठितः धनुर्वेदे च निष्ठितः धनुर्वेदे च निष्ठितः
सर्वशास्त्रार्थतत्त्वज्ञः यशास्त्रार्थतत्त्वज्ञः सर्वशास्त्रार्थतत्त्वज्ञः स्मृतिमान् प्रतिभानवान् स्मृतिवान् प्रतिभानवान् सर्वलोकप्रियः साधुः सर्वलोकप्रियः साधुः दीनात्मा विचक्षणः दीनात्मा विचक्षणः अधीनात्मा विचक्षणः सर्वदा विगतः सद्भिः सर्वदा विगतः सद्भिः समुद्र इव सिन्धुभिः समुद्र इव सिन्धुभिः आर्यः सर्वसमश्चैव आर्यः सर्वसमश्चैव सदैव प्रियदर्शनः सदैव प्रियदर्शनः स च सर्वगुणोपेतः कौसल्यानन्दवर्धनः समुद्रैव गाम्भीर्ये धैर्येण हिमवानिव विष्णुना सदृशो वीर्ये सोमवत्प्रियदर्शनः कालाग्निसदृशः क्रोधे कालाग्निसदृशः क्रोधे क्षमया पृथिवी समः धनसेन समस्त्यागे ये धर्म सत्ये धर्म इव परः तमेवं गुणसम्पन्नं रामं सत्यपराक्रमम् ज्येष्ठं श्रेष्ठगुणैर्युक्तं प्रियं दशरथसुतं प्रकृतीनां हितैर्युक्तं प्रकृतिप्रियकाम्यया यौवराज्येन संयोक्तम् ऐच्छत्प्रीत्या महीपतिः अरे मुझे लामा अडियन स्वामी अरे One minute, sorry.